అదే పుల్లడి ఆ పుల్లని పుల్లబెట్టి సమయం వేయండి దొడ్డి దొడ్డి అయ్యారు అయ్యారు ओम सप्तते अग्ने समिद सप्तविश्वागतप्रजे सप्तधावत्रियाणि सप्तहोत्रा सप्तधात्वा हिरन्धे सप्तयोनिरहंसाश्रेण हिरण्येश्वरविक्रमे देवानरेवरं तमोनमध्यभागं रे स्वाहा ते विष्णु परमात्मने नमः ओम असाधारां यहोदे अदार्मे धारा सजीवा एषा होयते दुरस्यवाय नमेषा धारा वदिन्मोगिर्मान्यनितः आद्येन यहोदेवी गोवाद्यं यद्वैवास्मै देव्यो वरुन्धेयं कामानेव वरुन्धे महापूर्णावधिमहोत्तसम्मोऽस्तु पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते महापूर्णावधिमहोत्तसम्मोऽस्तु ओमां देज्ञपुरुषाय नमः